Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Gopika Gita. This prayer is taken from the 10th chapter of Bhagavata, the story of Lord Vishnu as told to King Jayamejaya by Sage Sukha. Gopi is a Sanskrit word originating from the word Gopa. Gopi is also called as supreme knowledge. These beautiful verses reveal the staunch devotion of young maidens of cowherds of Yadava clan to Lord Krishna. रहसि संविदं कृष्ण हृच्छयोदयं प्रहसिताननं कृष्ण प्रेमवीक्षणं बृहदुरश्रियो कृष्ण वीक्षधामते मुहुरतिस्पृहा कृष्ण मुह्यते मनः रहसि संविदं कृष्ण हृच्छयोदयं प्रहसिताननं कृष्ण प्रेमवीक्षणं बृहदुरश्रियो कृष्ण वीक्षधामते मुहुरतिस्पृहा कृष्ण मुह्यते मनः रहसि संविदं कृष्ण हृच्छयोदयं प्रहसिताननं कृष्ण प्रेमवीक्षणं बृहदुरश्रियो कृष्ण वीक्षदामते मुहुरतिस्पृहा कृष्ण मुह्यते मनः व्रज मनोकसां कृष्ण व्यक्तिरङ्गते रुजिनहन्त्यलं कृष्ण विश्वमङ्गलं त्यज मनाक् च न कृष्ण त्यत्स्पृहात्मनां स्वजन हृद्रुजां कृष्ण यन्निषूदनम् व्रज मनोकसां कृष्ण व्यक्तिरङ्गते रुजिनहन्त्यलं कृष्ण विश्वमङ्गलं त्यज मनाक् च न कृष्ण त्यत्स्पृहात्मनां स्वजन हृद्रुजां कृष्ण यन्निषूदनम् व्रजमनोकसां कृष्ण व्यक्तिरङ्गते रुजनहन्त्यलं कृष्ण विश्वमङ्गलं त्यजमनाक्चन कृष्ण तत्स्पृहात्मनां स्वजनहृद्रुजां कृष्ण यन्निषूदनम् यत्ते सृजात चरणाम्बुरुहं स्तनेश भीताः सनैः प्रिय ददीमहि कर्कशेषु तेना तवी मटसि तद्व्यतते न किं स्वेत् कूर्पादि बिभ्रमति धीर्भव दायुषां नः यत्ते सृजात चरणाम्बुरुहं स्तनेश भीताः सनैः प्रिय ददीमहि कर्कशेषु तेना तवी मटसि तद्व्यतते न किं स्वेत् कूर्पादि बिभ्रमति धीर्भव दायुषां नः यत्ते सृजात चरणाम्बुरुहं स्तनेश भीताः सनैः प्रियददीमहि कर्कशेषु तेनाटवीमटसि तद्व्यततेन किं स्वेत् कूर्पादिबिभ्रमति धीर्भवदायुषां नः श्री सुख उवाच इति गोप्यः प्रगायन्त्यः प्रलपन्त्यश्च चित्रदा रुरुदुः सुस्वरं राजन् कृष्ण
दर्शन लालसाः। श्रीसुक उवाच इति गोप्यः प्रगायन्त्यः प्रलपन्त्यश्च चित्रदा रुरुदुः सुस्वरं राजन् कृष्ण दर्शन लालसाः। श्रीसुक उवाच इति गोप्यः प्रगायन्त्यः प्रलपन्त्यश्च चित्रधा रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसाः। तासाम आविरभ्रूचौरिः समयमान मुखाम्बुजः पीताम्बरधरः स्रग्वी साक्षान् मन्मथः। तासाम आविरभ्रूचौरिः समयमान मुखाम्बुजः पीताम्बरधरः स्रग्वी साक्षान् मन्मथः। तासाम आविरभ्रूचौरिः समयमानमुखाम्बुजः पीताम्बरधरः स्रग्वी साक्षान् मन्मथः। तं विलोक्यागतं प्रेष्टं प्रीत्युत्फुल्लदृशो बलाः उत्तस्तुर्युगपत् सर्वास् तन्वः प्राणम् इवागतं। तं विलोक्यागतं प्रेष्टं प्रीत्युत्फुल्लदृशो बलाः उत्तस्तुर्युगपत् सर्वास् तन्वः प्राणम् इवागतं। तं विलोक्यागतं प्रेष्टं प्रीत्युत्फुल्लदृशो बलाः उत्तस्तुर्युगपत् सर्वास् तन्वः प्राणम् इवागतम्। इति श्रीमद्भागवत महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नामैकत्रिंशोऽध्यायः। इति श्रीमद्भागवत महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नामैकत्रिंशोऽध्यायः। यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष श्रीकृष्ण। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण।
अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.